वायुव्यवसे कृष्णा गोदावरी ब्राह्मण हरिहर गुरुचर सरितोस्मिन् वर्तमान व्यावहारिक चांद्रमानेन प्रभवादि षष्ठ संवत्सरे विश्वावसुनाम संवत्सरे दक्षिण शरदृतौ कार्तिकमासे कृष्णपक्षे च पंचम्यावासरः उपरि षष्ट्यां वासरः वासरस्तु इन्दुवासरे शुभ रामहर्षाङ्कामः सामप्रियाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणानाथाय नमः प्रमादाधिपाय नमः मृत्युंजयाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः व्योमकेश नमः सेनजनकाय नमः रुद्राय नमः स्थाणवे नमः अष्टमूर्ते नमः सात्विकाय नमः विक्ताय नमः सहस्राक्षाय नमः सहस्रपादे नमः अपवर्गप्रदाय नमः अनन्तारकासुराय नमः श्री उमामहेश्वर स्वामिने नमो नमः ओम केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः अनिरुद्धाय नमः बृहत्तमाय नमः दोक्षाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः प्रकृत्यै नमः विकृत्यै नमः विद्याय नमः सर्वभूत ज्येष्ठान् भावस्त्रमोऽभ्यवस्त्रासजाः भूयमानाः ऐचन्द्रावृतमोहन्यवस्वानदनो देवसोमः वस्त्रिक्मार्थेक्षणतमे उपवीतार्थेक्षरामि श्रीरङ्गान् धारयामि आयनेरणभूमा आरोहन्तकृष्णेः तदा सुन्दरीगान् समुद्रस्तु गृहाणि अलङ्कनार्थे हरिद्राचूर्णं सर्वमे कुङ्कुमचूर्णमिलेध्वमे सुमङ्गलीर्यमदोरमा समेतवसरा शोभाज्ञमस्मै चत्वायादास्तविपरीतना कुङ्कुमविलेपनं परिकल्पयामि अक्षतలు వేస్తునండి ఓం నిదానపదే నమః ఓం నిదానపదాంతికాయ నమః ఓం ఊర్ధ్వాయ నమః ఓం ఊర్ధ్వలింగాయ నమః హిరణ్యాయ నమః హిరణ్యలింగాయ నమః సువర్ణాయ నమః ఓం సువర్ణలింగాయ నమః ఓం దివ్యాయ నమః ఓం దివ్యలింగాయ నమః భవాయ నమః భవలింగాయ నమః శర్వాయ నమః ఓం శర్వలింగాయ నమః ఓం శివాయ నమః ఓం శివలింగాయ నమః జ్వరాయ నమః జ్వరలింగాయ నమః ఆత్మాయ నమః ఆత్మలింగాయ నమః ఓం పరమాయ నమః परमलिंगाय नमः ओम एतत् सौरसूर्यस्य श्रवणलिंगघ्रस्थापयति पाणिमन्त्रं पवित्रं ओम नमो भगवते